दयात् धनधराये विद्महे सर्वसिद्धये च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रवणाममृतस्य गोपाः पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमधूर्या प्रतीचि मे नागं हविषा यजामः मेधा विष्णुदुर्गाय विचक्रमे महीं दिवं पृथिवी मन्तरिक्षम् सच्छ्रणेति श्रवयिच्छमाना पुण्यग्श्लोकं यजमानाय कृण्वति कृतवती सवितराधिपत्यैः पयस्वती रन्तिराशानो अस्तु विष्णुपत्न्यघोरा ते सहसो रामनोदा बृहस्पतिर्मातरिश्वोत वायुः सन्धु वाना पाता अभिनो गृणन्तु विष्णम्भादिवधरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी शन्नो मित्रः शम्वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तत्त्वरमवतु अवतु मा अवतरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूया सम्प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमति देवेभ्यो वाचमद्यासगम् शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नु मदन्तु शान्ति शान्ति शान्तिः तच्छञ्योरावृणीमहे दातुं यज्ञाय दातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः शन्नो वातः पवताम् मातरिश्वाशन्नस्तपतु सूर्यः अहानि सम्भवन्तु नः सगं रात्रिः प्रतिधीयताम् शमुषा नो व्युच्छतु शमादित्य उदेतु नः शिवानः सन्तमा भव सुमृडीका सरस्वती माते व्योमसन्दृशि क्रीडायैवास्त्वशिवास्तु मद्वास्तु मन्तो भूयास्ममावास्तु छेत्स्मह्यमास्तु स भूयास्मान् द्वेष्टियं च वयम्
विष्माः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्म प्रतिष्ठायाश्चित्मह्य प्रतिष्ठस्स भूयान् योऽस्मान् वेष्टियं च वयं विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः स्वगं हि विश्वभेषजो देवानां दूत ईयसे स्वामिमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः यदो वादते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् तदा नामः आवहवात आवातु भेषजम् शम्भूर्मयो भूर्नो हृदे प्रण आयुगुंषितारिषत् इन्द्रस्य गृहसिदं त्वा प्रपद्ये स गोस्वाः सहयन्मे अस्ति तेन प्रपद्ये भुवः प्रपद्ये शुभः प्रपद्ये भूद्भुवः शुभः प्रपद्ये वायुं प्रपद्येना तां देवतां प्रपद्ये स्मानमाघनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्ये ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरम् बृहदग्नयः पर्वताश्च यया पात स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहासिष्ठं मयि मेधां मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजा मयेन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो राजो दधातु युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः अन्नामित्रवरुणामहन्तामदिति सिन्धु पृथिवी उदद्योश्चित्र आभुवदूती सदा वृधः सखा कया सतिष्ठया वृता त्वा सत्यो मदाना मगं हिष्ठो मत्सदन्धसः दृढाति दारुदेवसोऽभिषु नः सखी नाम पिता जरितॄणा सदं भवा स्युतिभिः वयः सुपर्णा उपसे दुरिन्द्रं प्रियमे धर्षयो नाधमानाः अबद्धान्तमो क्षर्म मध्यस्मा निधयेव बद्धाने सन्नो देवी रभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानापार्याणां क्षयन्ति शर्षणीनां अपवयागामि भेषजं मित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूया सुर्योस्मान्
द्वेष्टियं च वयं द्विष्मः आपोहिष्ठामयो भुवस्तानवोर्जे दधातना महेरणाय चक्षसे यव शिवदमो रसस्तस्य भाजयते हनः शतीरिव मातरः तस्मारङ्गमामभो यस्य क्षयाय जिन्वथा आपो जनयथा च नः शान्ता साग्निना शान्ता सा मे शान्ता सुचगं समयतो अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं शुचगं समयतो शान्ता सादित्येन शान्ता सा मे शान्ता सुचगं समयतो पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्योशान्ति शान्तिरवान्तरदिशान्तिरग्निशान्तिर्वायुशान्तिरादित्यशान्तिश्चन्द्रमाशान्तिर्नक्षत्राणि शान्तिरापश्शान्तिरोषधयशान्तिर्वनस्पतयशान्तिर्गौ शान्तिरजशान्तिरश्वशान्तिपुरुषशान्तिर्ब्रह्मशान्तिर्ब्राह्मणशान्तिशान्तिरेव शान्तिशान्तिर्मे अस्तु शान्तिः यहगं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ह श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानिमो तिष्ठन्तमनो तिष्ठन्तु मामाग्रश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिशुः उदायुषा स्वायुषदोषधीनागं रसेन पर्जन्यस्य सुष्मेनोदश्च अमृतागम् अनो चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरते पश्येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं भवाम शरदशतं शृणवाम शरदशतं ब्रब्रवाम शरदशतमजीतास्याम शरदशतं ज्योक्षसूर्यं दृशे यमुदगान् महतो नवा बिभ्राजमानः शरीरस्य मध्यात् समावृषभोरोहिताक्षस्वर्यविपश्चिन्मनसा पुनादो ब्रह्मणश्चोतन्यसि ब्रह्मण आने स्व ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणामहि धारितमेन महदन्तरिक्षं दिवं दाधार पृथिवीगं सदेवा यदहं वेद तदहं धारयामि मामद्
वेदाधिविस्रसते मनीषेमाविशतागं समीचीभूतस्य भव्यस्यावरुध्यै सर्वमायुरयानि सर्वमायुरयानि आभिर्गेर्भिर्यदतो नवो नमः व्याय हरिवो वर्धमानः स्तोत्रेभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अथ ते श्यामा ब्रह्म प्रावादे स्म तन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः श्रीक्षाम्याख्यास्यामः वर्णस्वरः मात्राबलमसन्तानः इत्युक्तस्येक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवक्त्वस अथातः सगंहिताय उपनिषदं व्याख्यास यामः पञ्चस्वधिकरणेषु अभिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामः संहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् यौरुत्तररूपम् आकाशसन्धिः वायुः सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्ते वास्युत्तररूपम् विद्यासन्धिः प्रवचनगं सन्धानम् इत्यधिविद्यम् अथाधि प्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगं सन्धानम् इत्यधि प्रजम् अथाध्यात्मम् अधराहनुपूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मनि मामः सगंहिताः य एवमेतामः सगंहिता व्याख्याता वेदान्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृता सम्बभूव समेन्द्रो मेधया स्पृणातो अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षण जिह्वा मे मधुमत्तमा कर्णाभ्यां भोरिविश्रव ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाया आवहन्ति वितन्वाना पूर्वाणा चेरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह मदां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः
स्वाहा यशो जने सानि स्वाहा श्रेयान वस्यसो सानि स्वाहा अन्वाभग प्रविशानि स्वाहा समाभग प्रविश स्वाहा अस्मिन् सहस्रसाखे भगहं त्वयि मृजे स्वाहा यथा प्रवदायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः हातरायन्तु सर्वतः स्वाहा प्रतिवेशासि प्रमाभाहि प्रमावद्य स्वा भूर्भुवस्तु वरिति वा एतास्तिस्रो व्याहृतयः तासामुहस्मैतां चतुर्थे माहाचमस्यः प्रवेदयते माहा इति ब्रह्मा आत्मा अङ्गान्यन्या देवता भोरिति वा अयं लोकः भुव इत्यन्तरिक्षम् सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमा चन्द्रमसा पाव सर्वाणि ज्योतिगं शिमहीयन्ते भरिधिवार्चः भुव इति सामानि भवरिति यजोगं शि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः रायो वेद वेद ब्रह्म सर्वेऽस्मै देवा बलिमावहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इव वलम्बते इन्द्रयोनिः यत्रासौ केशान्तो विवर्तते वाक्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति इति वायौ सुवरित्यादित्ये इति ब्रह्मणे आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धमृतम् इति प्राचीनयोग्योपास्वान्तरिक्षन्द्योर्दिशावातरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवाषधयो वनस्पतयाकाश आत्मा इत्यधिभूतम् अथाध्यात्मानो व्यानोपान उदानः समानः चक्षुष्वा ब्रह्मणो वाक्प्रगे चर्म
मागं सग्रस्थावास्थि मज्जा एतदधि विधाय ऋषिरवोचते वां संवा इदगं सर्वं पांते नैव पान्तग्रस्तृणातीति ओमिति ब्रह्मा ओमितिदगं सर्वम् ओमित्येतदनुकृतिहस्मवा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं शोमिति शस्त्राणि शगुं सन्ति ओमित्यध्वर्यो प्रतिगदं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च यन्द्रस्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजास्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तवैति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः अद्धितपस्तद्धितपः अहं वृक्षस्य रेरिव कीर्ते पृष्ठं गिरेरिव ऊर्ध्वपवित्रो भाजिनीव स्वमृतमस्ति द्रविणगं समर्थसा सुमेधा अमृतोक्षितः वेदानुवचन वेदमनुच्याचार्योऽन्ते वासिनमनुषास्ति सत्यं वदा धर्मं चर स्वाध्यायान्मादः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचना ध्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव अन्यनवद्यानि कर्माणि तानि सेवितव्यानि इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन
प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा भात् एतत्र ब्राह्मणा सम्मर्षिणः युक्ताः अलोक्षधर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु एतत्र ब्राह्मणा सम्मर्षिणः युक्ताः अलोक्षधर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एषादेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रश्रं वरुणः शन्नो भवत् इन्द्रो बृहस्पतिः नो विष्णुरुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशम् कृतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्ममिदा आप्नोति परम् तदेशाभ्युक्ता सत्यम् ज्ञानमनन्तम् ब्रह्मा यो वेदनिहितं गुहायां परमे व्योमन् स्वश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्नेरापः अभ्यः पृथिवी पृथिव्या ओषधयः ओषधेभ्योऽन्नम् अन्नात् पुरुषः एष पुरुषान्नरसमयः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा प्रेष श्लोको भवति अन्नाद्वै प्रजा प्रजायन्ते याः काश्च पृथिवीगश्रिताः अथो अन्ने नैव जीवन्ति अथैनदपि अन्त्यन्ततः अन्नगं हि भूतानाज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैतेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते अन्येन वर्धन्ते अद्यते
इति च भूतानि तस्मादन्नन्तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तरात्मा प्राणमयः तेनैष पूर्णः तवायेष पुरुषविध एव तस्य पुरुषविधता तस्य प्राण एव शिरः दक्षिणः पक्षः अपान उत्तरः पक्षः पृथिवी पुच्छं प्रतिष्ठा श्लोक भवति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्चे प्राणो हि भूतानामायुः सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शरीर आत्मा तस्माद्वा एतस्मात् प्राणमयात् अन्यान्तर आत्मा मनोमयः तेनैष पूर्णः एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य यजुरेव शिरः दक्षिणपक्षः सामोत्तरः पक्षः अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा यथो वाचो निवर्तन्ते आनन्दं ब्रह्मणो विद्वान् तस्यैष एव शरीर आत्मा तस्माद्वा एतस्मान्मनोमयात् अन्यान्तर आत्मा विज्ञानमयः तेनैष पूर्णः एष पुरुषविध एव तस्य पुरुषविधता अयं पुरुषविधः तस्य श्रद्धैव शिरः दक्षिणपक्षः सत्यमुत्तरः पक्षः योग आत्मा महः पुच्छं प्रतिष्ठाप्येष श्लोक भवति विज्ञानै यज्ञन्तनुते कर्माणि तनुते पिता विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनोहित सर्वाङ्गमान् समश्नुत इति तस्यैष एव शरीर आत्मा यपर्वस्यास्माद्वा एतस्माद् विज्ञानमयात् अन्यान्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य प्रियमेव शिरः मोद दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेत् वेद सन्तमेनन्ततो विदुरिति यैष एव शरीर आत्मा
पूर्वस्यातोनु प्रश्न्याः कुतः विद्वानमं लोकं प्रेत्या कश्चन गच्छति आहो विद्वानमं लोकं प्रेत्या कश्चित् समश्नुत सोकामयता बहुस्यां प्रजायेयेति सदपदप्यता सतपस्तप्त्वा इदं सर्वमसृजता यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्छत्यच्च भवत् निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च विज्ञानञ्च विज्ञानञ्च सत्यं च नृतं च सत्यमभवत् यदिदं किञ्च सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै सदा जायत तदात्मानग् स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतम् रसो वै सः रसगृह्येवायं लब्ध्वानन्दी भवति स्वह्येवान्यात्तप्राण्यात् यदेष आकाश आनन्दो न स्यात् एषह्येवानन्द याति यदा ह्येवैष एतस्मिन्न दृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठा विन्दते तथसो भयङ्गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते तथस्य भयं भवति तत्त्वेव भयं विदुषो मन्त्वा न स्यात्त्वेष श्लोको भवति ईशास्मात् वातः पवते शोदेति सूर्यः ईशास्मादग्निश्चेन्द्रश्च मृत्यर्थावति पञ्चम इति ईशानन्दस्य मीमागुंसा भवति युवास्यात् साधु युवात् ध्यायः आशिष्ठो दृढिष्ठो बलिष्ठः ध्येयं पृथिवी सर्वा वित्तस्य बोन्मास्यात् एको मानुष आनन्दः ध्येये शतं मानुष आनन्दाः स एको मनुष्यगन्धर्वानामानन्दः श्रोत्रियस्य च कामहतस्य ध्येये शतं मनुष्यगन्धर्वानामानन्दाः स एको देवगन्धर्वानामानन्दः श्रोत्रियस्य च कामहतस्य ध्येये शतं देवगन्धर्वाणामानन्दाः स एकः पितृणाञ्चिरलोकलोकानामानन्दः श्रोत्रियस्य च कामहतस्य ध्येये शतं पितृणाञ्चिरलोकलोकानामानन्दाः स एकाजानजाना देवानामानन्दः श्रोत्रियस्य च कामहतस्य ध्येये शतमाजानजाना देवानामानन्दाः स एकः कर्मदेवाना देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य च कामहतस्य ध्येये शतं कर्म देवानां
देवानामानन्दः स एको देवानामानन्दः ये सतन् देवानामानन्दः एक इन्द्रस्यानन्दः क्षत्रियस्य च कामहतस्य ये शतमिन्द्रस्यानन्दः स एको बृहस्पतेरानन्दः श्रोत्रियस्य च कामहतस्य ये शतं बृहस्पतेरानन्दः एक प्रजापतेरानन्दः श्रोत्रियस्य च कामहतस्य ये शतं प्रजापतेरानन्दः एको ब्रह्मणानन्दः श्रोत्रियस्य च कामहतस्य जयश्चायं पुरुषे सवादित्ये स एकः य एवं वित् एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति पदप्येनश्रो भवति यथो वाचो निवर्तन्ते प्राग्रमनदातः आनन्दं ब्रह्मणो विद्वानभिभेदि उदस्य नेति एतगं भवावनतपति महगो साधुना करव इमहं पापमकरवमिति स य एवं विद्वानेते आत्मानज्ञ शृणुते ह्येवैष एते आत्मानज्ञ शृणुते य एवं वेदा इत्युपनिषत्
ಪಡತಿ ನೀ ಮೇನಿಂದ ಬಂಗಾರು ನೀ ತನು ಕಾಂತಿ ಪ್ರತಿ ವಚ್ಚಿನ ಬಂಗಾರು ಬಿಟ್ಟೆ ವೇಳೆ ಪಡತಿ ನೀ ಮೇನಿಂದ ಬಂಗಾರು ನೀ ತನು ಕಾಂತಿ ಪ್ರತಿ ವಚ್ಚಿನ ಪ್ರಯಚ್ಛ ಪ್ರಯಚ್ಛ